एतावता वयं गतिबुद्धिप्रत्यवसानार्थशब्दकर्मा कर्मकाणामनिकर्ता सनौ इति सूत्रस्य ईषत् परिचयं प्राप्तवन्तः। अर्थात् अस्मिन् सूत्रे कति पदानि सन्ति, कानि तानि पदानि, पदेषु समासः कः, विग्रहवाक्यं कथं वर्तते समस्तपदानां, तेन कथं पदानाम् अर्थः सम्पन्नः इति एते अंशाः अस्माभिः दृष्टाः। तत्र सामान्यः कश्चन अर्थः अस्माभिः ज्ञातः। अधुना विस्तरेण तस्य व्याख्यां पठामः गतिबुद्धिसूत्रस्य। एतावद् अधीतं खलु। सूत्रार्थः अस्माभिः अध्येतव्यः। इतः आरभ्य सूत्रार्थः अस्ति। सूत्रस्य अर्थः कः? गत्यर्थकानां, बुद्ध्यर्थकानां, प्रत्यवसानार्थकानां, शब्दकर्मणाम् अकर्मकाणां च धातूनाम् अनिकर्ता नौ कारकसंज्ञकः सन् कर्मसंज्ञः भवति इति एवं सूत्रार्थः आगतः। इतोपि विस्तरेण पश्यामः। गत्यर्थकानां, बुद्ध्यर्थकानां, प्रत्यवसानार्थकानां। प्रत्यवसानं नाम कः अर्थः पठितः? प्रत्यवसानं नाम भोजनं, भोजनार्थकाः। साधु। प्रत्यवसानार्थकाः नाम के? भोजनार्थकाः इति। तेषां तदर्थकानां भोजनार्थकानां धातूनां प्रयोगे एवं शब्दकर्मणां, शब्दकर्म नाम किमधीतम्? शब्दकर्म नाम यथा वेद, यस्यां क्रियायां शब्दः कर्मत्वेन अस्ति सः धातुः शब्दकर्मः। तेषां प्रयोगे अकर्मकाणाम्, अकर्मकाणां नाम एतावता ये अकर्मकाः वर्तन्ते तेषां प्रयोगे इत्येव अर्थः आगतः। अकर्मकाणां प्रयोगे अनिकर्ता नौ कारकसंज्ञः सन् कर्मसंज्ञः भवति। अकर्मक इति शब्दस्यापि विवरणम् अन्यस्यापि विवरणम् अग्रे इतोपि आयाति। अनिकर्ता, अनिकर्ता नाम, अनिकर्ता इत्यस्य विग्रहवाक्यम् अस्माभिः दृष्टं खलु। किं स्मरन्ति वा? अनिकर्ता नाम कथं विग्रहवाक्यं दृष्टम्? अनिकर्ता इत्यस्य विग्रहवाक्यं किं दृष्टम् अस्माभिः? निच् प्रयोगे प्रयोगं नास्ति। एवं अनिकर्ता नाम यत्र निच् प्रयोगः नास्ति इति अर्थः अस्ति। साधु, भवता अर्थः उच्यते। अहं विग्रहवाक्यं पृच्छामि। नाणि अणि नाणि अणि अणेकर्ता अणिकर्ता। एवं
न निहि अणिः अणेः कर्ता अणिकर्ता इति विग्रहवाक्यं दृष्टम्। ध्वनिः प्रतिध्वनिः आयाति तस्मात्। न अणिः अणिः अणेः कर्ता अणिकर्ता इति खलु पठितम्। नि इत्यनेन कस्य स्वीकारः? णि नाम कः? नि इत्यस्य कः अर्थः? णिच् णिच् प्रत्ययस् निच्। नि इत्यनेन अत्र कस्य ग्रहणं? निचः ग्रहणम्। अतः अणि नाम निच् रहितः। भवता भावः उक्तः खलु, अर्थः उक्तः खलु, सः एवम् आयाति। नि इत्यनेन निच्, अणि नाम यत्र निच् नास्ति तत्र, अणिकर्ता नाम निचः अभावे क्रिया या अस्ति तस्याः क्रियायाः कर्ता सः अणिकर्ता इति खलु अस्माभिः अर्थः पठितः। विग्रहवाक्यं तु न णिः अणिः अणेः कर्ता अणिकर्ता इति अधीतम्। अधुना तस्य विवरणं इतोपि विस्तरेण प्रायः भवति अत्र। अणिकर्ता, अणिकर्ता नाम अनुत्पन्ने निचि यः कर्ता सः। कः अर्थः अणिकर्ता नाम? अनुत्पन्ने निचि यः कर्ता अस्ति सः अणिकर्ता। रामः वनं गच्छति, अत्र गम इति धातुः, तत्र निच् प्रत्ययः उत्पन्नो वा? रामः वनं गच्छति, गच्छति निजन्तप्रयोगो वा गमयति इति निजन्तप्रयोगो वा? गमयति इति निजन्तप्रयोगः। गच्छति इति निच् रहितप्रयोगः खलु। गच्छति गच्छति इति निच् रहितः नाम तावत् एतावत् पर्यन्तं तत्र निच् न उत्पन्नः, अनुत्पन्नः निच् अत्र वर्तते। नाम निच् उत्पन्नः एव नास्ति, गच्छति। तत्र गमनक्रियायां कर्ता कः वर्तते? यत्र निच् नोत्पन्नः तादृशी या क्रिया प्रतिध्वनिरस्ति क्वचित्, ममैव ध्वनिः मया श्रूयते। यत्र निच् नास्ति तादृशी अवस्थाया अस्ति। नाम रामः वनं गच्छति इति वाक्यं, तत्र गम इति धातुः निच् रहितः, तत्र यः कर्ता रामः कर्ता सः अणिकर्ता नाम। निज रहिते यः कर्ता अस्ति सः अणिकर्ता, निजन्ते यः कर्ता अस्ति सः निचिकर्ता, निकर्ता अथवा नौकर्ता। निजन्त प्रयोगे गमयति इति निजन्तस्य प्रयोगे तस्य गमयति इति निजन्तस्य कर्ता अन्यः, गच्छति इति प्रयोगे गमधातोः कर्ता अन्यः। निज अनुत्पन्ने सति कर्ता यः वर्तते सः अणिकर्ता। तस्य नौ तस्य कर्तुः, निज रहिते यः कर्ता अस्ति तस्य कर्तुः नौ। नौ नाम उत्पन्ने निचि। नौ इत्यस्य कः? णि इति शब्दस्य नौ इति सप्तमी एकवचनं। नौ इत्यनेन कः अर्थः? निचि उत्पन्ने सति। अत्र अस्माभिः णि इति शब्देन निच् स्वीकृतः, तेन यत्र यत्र नी इति श्रूयते अस्मिन् सूत्रे, अस्य सूत्रस्य प्रसङ्गे वा, तत्र णि इत्यनेन निचः ग्रहणम्। णि इति णिङ् इति अन्यः अपि कश्चन प्रत्ययः अस्ति, सः अत्र न स्वीक्रियते, व्याख्यानेनैव सः विषयः ज्ञायते। निच् इति प्रत्ययः, एवं च अयं निच् निङ् प्रत्ययः सर्वेभ्यः धातुभ्यः नोक्तः भवतु, सः अपरः विषयः। अत्र णि इत्यनेन कः स्वीकर्तव्यः? निच् स्वीकर्तव्यः। अणिकर्ता इत्यस्य अर्थः निच् रहिते यः कर्ता अस्ति सः इति निष्पन्नः। तस्य कर्तुः नौ। नौ नाम उत्पन्ने निचि, अर्थात् निच् प्रत्ययः यदा धातोः कृतः तदा कर्मसंज्ञा भवति इत्यर्थः। स्पष्टं वा एतद्? अवगतं वा?
रामः वनं गच्छति इति वाक्ये गच्छति इति गमधातुः सः निजरहितः गच्छति इति गमधातुः सः निजरहितः तस्य निजरहितस्य प्रयोगे यः कर्ता अस्ति रामः तस्य रामस्य किं भवति नौ नौ नाम धातोः निच् प्रत्यये कृते तस्य कर्तुः राम इति अणिकर्तुः निच् प्रत्यये गम इति धातोः निच् प्रत्यये कृते कर्मसंज्ञा भवति अतः गमयति इति प्रयोगे राम इति निजरहिते कर्तुः कर्मसंज्ञा भवति इति निष्पन्नम् स्पष्टमिदम् स्पष्टम् अन्येषां अहम् अत्र प्रदर्शयामि एतद् वन् नोट् दृश्यते वा नैव दृश्यते न दृश्यते क्षम्यतां महोदय आगतौ वा एतावान् विलम्बः क्षम्यतां वैफै कनेक्ट् न कृतवः भवती पुनरेकवारं तर्हि सम्यक् भवति अधुना तु अहं वदामि यद् अधुना वदामि ततः प्राग् यदस्ति तत् सकृत् भवान् वीडियो अपि द्रष्टुं शक्नोति परन्तु पूर्वम् उक्तस्यैव अधुना इतोपि अनुवर्तनमस्ति अतः नूतनः विषयः नास्ति धन्यवादः रामः वनं गच्छति इति अस्ति अत्र गम इति धातुः निच् रहितः निच् रहितः खलु अयमत्र निच् रहितः अत्र कर्ता कः वर्तते गमधातौ कर्ता कः रामः यदा एतस्यैव धातोः निचं कुर्मः गम निच् इति यदा कुर्मः तदा अस्य कर्तुः रामस्य का संज्ञा भवति कर्मसंज्ञा भवति अर्थात् गच्छति इति यदा गमयति इति प्रयुज्यते गमयति इति लटि लड्वा भवतु लिट् लुटु लेट् लोटु लङ् लिङ् एतेषु लकारेषु केषुचिदपि लकारेषु निजन्तस्य प्रयोगे यः निजरहिते कर्ता अस्ति तस्य कर्तुः का संज्ञा भवति कर्मसंज्ञा तेन रामम् इति भवति अनभिहिते कर्मणि द्वितीया विभक्तौ रामं वनं गमयति एतस्य तु किञ्चिदपि परिवर्तनं नास्ति इदं गच्छति इत्यत्रापि कर्म एव वर्तते गमयति इत्यत्रापि तत् कर्म अस्ति तत्र नास्ति भेदः केवलं भेदः कुत्र एतस्माद् यदा निचं कुर्मः तदा यन्निष्पन्नं तत्र निजरहिते यः कर्ता रामः तस्य कर्तुः कर्म इति संज्ञा भवति कर्मणि च द्वितीया विभक्तिर्भवति इति अयं वर्तते विषयः अणौ कर्ता नाम निजरहिते यः कर्ता तस्य नौ निचि प्रयुक्ते सति कर्मसंज्ञा भवति इति एतावता अस्माभिः अधीतं तस्य अनन्तरं किं वर्तते इति पठामः गत्यर्थानां बुद्ध्यर्थानाम् अत्र टङ्कनदोषः अस्ति बुद्ध्यर्थानाम् इति भवेत् एतत् बुद्ध्यर्थानां गत्यर्थानां बुद्ध्यर्थानां प्रत्यवसानार्थानां शब्दकर्मणाम् अकर्मकाणां च प्रयोगे अनुत्पन्ने निचि यः कर्ता अधुना गच्छति इति एकम् उदाहरणत्वेन दृष्टं गच्छति इति गत्यर्थकः तथा केवलं गत्यर्थकाः एव न गत्यर्थकाः धातवः बुद्ध्यर्थकाः ये धातवः सन्ति ते प्रत्यवसानार्थकानां धातूनां यत्र क्रियायां शब्दः कर्मत्वेन अस्ति तेषां धातूनां प्रयोगे अकर्मकाणां च धातूनां प्रयोगे
यदि एतेभ्यः गत्यर्थकेभ्यः बुद्ध्यर्थकेभ्यः प्रत्यवसानार्थकेभ्यः निचं यदा कुर्वन्ति तदा निजरहिते यः कर्ता अनुत्पन्ने निचि यः कर्ता रामः वनं गच्छति अनुत्पन्ने निचि गच्छति इति अनुत्पन्नः निच तत्र यः कर्ता रामः इति कर्ता तस्य सः सः नाम सः कर्तुः निच सः कर्ता इति न सः कर्ता निचि उत्पन्ने सति गच्छति इत्यत्र यः धातुः गम् तस्माद् निचि उत्पन्ने सति निच् प्रत्यये कृते गमि इति निष्पन्नं तस्य लट्लकारे गमयति इति निष्पन्नं निचि उत्पन्ने सति नाम गत्यर्थकधातोः निच् प्रत्यये कृते सति बुद्ध्यर्थकधातोः निच् प्रत्यये कृते सति यः अनुत्पन्ने निचि कर्ता सः कारकसंज्ञकः तु भवत्येव कारकसंज्ञकः सन् कर्मसंज्ञकः अपि भवति इति एतत् सूत्रं बोधयति स्पष्टम् अवगतमिदं सर्वैः अन्ये सर्वे अवगतवन्तो वा राधा भगिनी लक्ष्मी भगिनी आं भगिनि आं भगिनि रघुनाथन् महोदयः अवगतवान् न वा आं महोदय किन्तु अहं प्रत्यवसानार्थं प्रत्यवसानार्थ नाम भोजनार्थकाः इति पूर्वं पठितम् अस्माभिः धन्यवादः इति एतस्य सूत्रस्य सामान्यः अर्थः एतावता अस्माभिः दृष्टः अनन्तरम् एकैकस्य उदाहरणं पठामः तदनन्तरं मूले या व्याख्या अस्ति तस्याः व्याख्यायाः विवरणं भवति अनन्तरम् उदाहरणानि गत्यर्थकाः प्रथमं किं वर्तते गति बुद्धि प्रत्यवसानार्थ इति खलु तत्र गत्यर्थकानां उदाहरणं पिता पुत्रं मन्दिरं गमयति सामान्यं वाक्यमिदं दत्तमत्र यद्यपि शत्रून् अगमयत् स्वर्गं वेद इति कुत्र कौमुद्याम् एवं श्लोकः एव कश्चन दत्तः यत्र गत्यर्थकाः प्रत्यवसानार्थकाः बुद्ध्यर्थकाः सर्वेपि तत्रैव सन्ति वेदार्थान् स्वान् अवेदयत् इति एवं श्लोकः एव कश्चन दत्तः यत्र एते सर्वेपि समुदायत्वेन वर्तन्ते गत्यर्थकाः सन्ति बुद्ध्यर्थकाः सन्ति प्रत्यवसानार्थकाः सन्ति एकस्मिन्नेव श्लोके एते सर्वेपि विषयाः प्रदर्शिताः उदाहरणत्वेन सारल्येन अवगमनार्थम् इमानि अन्यानि उदाहरणानि अत्र स्वीकृतानि गत्यर्थकानाम् उदाहरणं वर्तते पिता पुत्रं मन्दिरं गमयति यदि एषः कीदृशः वर्तते प्रयोगः पिता पुत्रं मन्दिरं गमयति कीदृशः अयं प्रयोगः कर्मणि प्रयोगः वा भगिनि कर्मणि प्रयोगो वा सम्यक् पश्यतु कर्तरि प्रयोगः तत्र तु नास्ति संशयः कीदृशः नाम अत्र विशेषाः के सन्ति गमयति इति सामान्यः प्रयोगो वा निच् प्रत्यय निजन्तप्रयोगः गमयति इति निजन्तप्रयोगः वर्तते एवं न वा आम् निजन्तप्रयोगः लक्ष्मी भगिनी अवगतवती वा आं भगिनि अवगतम् पिता पुत्रं मन्दिरं गमयति इति निजन्तप्रयोगः अस्ति कर्मणि प्रयोगः नाम कथं भवति गम्यते ग्रामः गम्यते इति भवति स्पष्टमिदम् आं भगिनि तर्हि अत्र गमयति इति निजन्तप्रयोगः वर्तते निजन्तप्रयोगे किम् अत्र कर्म द्वयं वर्तते एवं न वा यदि निच् रहितः तर्हि वाक्यं कथं स्यात् वक्तुं शक्नुवन्ति वा पिता पुत्रं मन्दिरं गमयति निजेव नास्ति इति चिन्तयन्तु तदा
तदा पुत्रः मन्दिरं गच्छति। एवं साधु कथं वाक्यं स्यात् निच् रहिते पुत्रः मन्दिरं गच्छति इति स्यात् पितापि न भवति पुत्रः अपि कर्मसंज्ञकः न भवति गमयति इत्यपि न भवति गच्छति इति भवति निज रहिते आदौ धातुः कथं भवति इति चिन्तनीयं गमयति इति निजन्तप्रयोगः निज रहिते कथं भवति प्रयोगः कथं भवति पुत्रः मन्दिरं गच्छति पुत्रः मन्दिरं गच्छति इति प्रयोगः भवति तत्र कर्ता कः गच्छति इत्यत्र पुत्रः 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 निजरहिते कर्ता वा न वा सः आम् अतः तस्य पुत्रस्य का संज्ञा भवति अनेन सूत्रेण गतिबुद्धिप्रत्यवसानार्थ इति सूत्रेण कर्मसंज्ञा भवति कर्मसंज्ञा अतः कर्मणि का विभक्तिः कृता द्वितीया विभक्ति एवं मन्दिरस्य कथं कर्मसंज्ञा ईप्सिततमम् ईप्सिततमं कस्य ईप्सिततमं कर्तुः पुत्रस्य ईप्सिततमम् पुत्रस्य ईप्सिततमम् एवं न वा अन्ये सर्वे अवगतवन्तो वा अवगतवन्तो वा न वा किम् अन्ये अवगतवन्तः एवं महोदय कुत्रापि संशयः नास्ति खलु अत्र भगिनी पुत्रः मन्दिरं गच्छति अतः पिता पुत्रः मन्दिरं गच्छति नाम सः स्वयं गच्छति तत्र कर्ता अस्ति पिता आयाति चेत् प्रेरणा भवति खलु यथा भवती स्वयं पठति अन्यः कश्चन उपवेश्य भवतीं पाठयति तर्हि सः प्रेरयति भवतीं पठितुं भवतीं प्रेरयति सः एवं न वा अस्तु भवती स्वयं न खादति अथवा स्वयं न गच्छति कुत्रापि अन्यः आगत्य तत्र गच्छतु इति आदिशति तेन भवती तत्र गच्छति इति चिन्तयतु तदा प्रेरकः अस्ति पिता अस्तु पितरं विना एव अयं स्वयं गच्छति तर्हि तदा निजन्तस्य प्रयोगः एव न भवति यदा निजन्तप्रयोगः भवति तदा कश्चन अन्यः प्रेरकः भवेत् तस्य प्रेरकस्य प्रयोजक इति व्यवहारः अवगतम् अस्तु भगिनि इदानीम् अवगतम् यः प्रेरयति एतां क्रियां करोतु इति तस्य प्रेरकस्य प्रयोजकः इति शास्त्रे व्यवहारः अस्ति यं प्रेरयति सः प्रयोज्यः अवगतं भगिनि अत्र पिता पुत्रं मन्दिरं गमयति प्रयोजकः कः पिता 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 प्रयोज्यः कः पुत्रः साधु साधु अवगतं खलु अन्यैः अपि अवगतं खलु आं भगिनि इति एवं प्रकारेण अत्र एकस्य वाक्यस्य प्रयोगे गमयति इति निजन्तस्य प्रयोगे गच्छति इत्यत्र निजरहिते यः कर्ता अस्ति तस्य कर्तुः कर्मसंज्ञा भवति कदा गमयति इति निजन्तप्रयोगे स्पष्टमेतद् अत्र पुत्रः मन्दिरं गच्छति निजरहितं वाक्यम् अनुत्पन्ने निच् कः कर्ता वर्तते अत्र अनुत्पन्ने निच् नाम निच् प्रत्ययः न कृतः तत्र कर्ता कः कर्ता पुत्रः एव पुत्र अत्र अनुत्पन्ने निचि पुत्रः कर्ता अस्ति गमधातोः निचि पुत्रस्य अनेन सूत्रेण कर्मसंज्ञा यदा वयं धातोः निच् प्रत्ययं कुर्मः तथा उत्पन्ने निचि कर्तुः कर्ता कः पुत्रः
तस्य कर्तुः अनेन सूत्रेण का संज्ञा भवति? का संज्ञा भवति? गतिबुद्धि प्रत्यवसानार्थ इति सूत्रेण कर्मसंज्ञा कर्मसंज्ञा भवति। अतः कर्मणि द्वितीया विभक्तौ पुत्रं मन्दिरं गमयति इति सिद्ध्यते। स्पष्टमिदम्? अनन्तरं बुद्ध्यर्थकानाम् उदाहरणं वर्तते। गुरुः शिष्यं वेदार्थं वेदयति। वेदयति बुद्ध्यर्थकाः नाम ज्ञानार्थकाः। बुद्ध्यर्थकाः इत्यस्य कः अर्थः? ज्ञानार्थकाः धातवः यदि प्रयुक्ताः तत्र निजरहिते यः कर्ता तस्य कर्तुः निजन्तप्रयोगे कर्मसंज्ञा भवति। गुरुः शिष्यं वेदार्थं वेदयति इति निजन्तप्रयोगः वर्तते। यदा अत्र निजरहितप्रयोगः स्यात् वाक्यं कथं भवेत्? निजरहितप्रयोगः यदि वेदयति अत्र धातुं जानन्ति वा? विद विद धातु विद धातु विद ज्ञाने आम् एवं विद ज्ञानार्थकः धातुः अतः एव बुद्ध्यर्थकः इति उक्तः। विद धातोः ज्ञानार्थकत्वम् अस्ति। एवं विद लाभे अपि अस्ति। विद् लाभे विद सत्तार्थकः अपि अस्ति। भिन्नेषु गणेषु भिन्नेषु अर्थेषु अयं विद धातुः अस्ति। अत्र विद्यमानः विदधातुः वेदयति इति अत्र यः विदधातुः सः ज्ञानार्थकः। एषः अदादिगणे विद्यमानः विदधातुः। अस्य किं भवति? निजरहिते कथं भवति प्रयोगः जानन्ति वा? विदधातोः निजरहिते प्रयोगः कथं स्यात्? वेत्ति वेत्ति शिष्यः वेदार्थं वेत्ति एवं एवं विदधातुः यः वर्तते सः अदादिषु विद्यमानः। अतः तस्य कथं रूपं भवति? तिङन्तं रूपम् इति चेत् वेत्ति इति रूपं भवति। स्पष्टं वा इदम्? अवगतं न वा? आं महोदय। आं भगिनि। अवगतं खलु? अतः अत्र वेदयति इति यः निजन्तः अस्ति तत्र मूलः धातुः वर्तते विद इति धातुः। तस्य निजरहिते केवले प्रयोगे वेत्ति इति भवति। किं भवति? वेत्ति इति लट्लकारे प्रयोगः। कः वेत्ति? शिष्यः शिष्यः वेत्ति। किं वेत्ति? वेदार्थं वेदः वेत्ति। वेदार्थं वेत्ति। वेदार्थं वेत्ति। शिष्यः वेदार्थं वेत्ति इति प्रयोगः। अत्र कर्ता कः? वेत्ति इति निजरहिते प्रयोगे कर्ता कः अस्ति? शिष्यः कर्ता। यदा विदधातोः निष्प्रत्ययं कुर्मः तदा लट्लकारे वेदयति इति निष्पन्नम्। तत्र कः वेदयति? कः बोधयति शिष्यं? गुरुः बोधयति खलु? गुरुः बोधयति। सः कर्ता वर्तते। वेदयति इति निजन्तप्रयोगे यः निजरहिते कर्ता कः? शिष्यः। तस्य का संज्ञा भवति? अनेन सूत्रेण कर्मसंज्ञा भवति। कर्मसंज्ञा। अतः किं निष्पन्नं? शिष्यं वेदार्थं वेदयति। शिष्यं वेदार्थं वेदयति। स्पष्टं वा इदम्? अवगतं वा? आं भगिनि। अस्तु। किमर्थम् अनेके न्यूनाः सन्ति जनाः? एवमेव सन्ति वा? अथवा विरामाः सन्ति? अनेके विरामाः दत्ताः। 3 दिनेषु कक्षा नासीत् अतः नागताः वा? सन्ध्या भगिनी तु उक्तवती नागच्छामि इति। इतोपि दशरा विरामाः एव प्रचलन्ति वा अन्येषाम्? दीपावलिपर्यन्तम् इति मन्ये।
दीपावलिपर्यन्तम् अतः एतस्य कथं निष्पन्नम् इति पश्यन्तु। गुरुः शिष्यं वेदार्थं वेदयति। यदि निजरहितः वक्तव्यः तर्हि शिष्यः कर्ता, शिष्यः वेदार्थं वेत्ति इति स्यात्। वेदं वेत्ति इति वेदार्थं वेत्ति। शिष्यः वेदार्थं वेत्ति। अनुत्पन्ने निचि कः कर्ता अस्ति अत्र? विदधातोः कर्ता कः? शिष्यः। शिष्यः। विदधातोः निचि शिष्यस्य कर्तुः शिष्यस्य का संज्ञा भवति अनेन सूत्रेण? कर्मसंज्ञा। तेन शिष्यं वेदयति। किं वेदार्थं वेदयति इति बुद्ध्यर्थकस्य उदाहरणम् एतत् सम्पन्नम्। प्रत्यवसानार्थकस्य उदाहरणं वर्तते। माता पुत्रम् ओदनं भोजयति। माता पुत्रम् ओदनं भोजयति। अत्र भोजयति इति भुजधातुः निजन्तप्रयोगः वर्तते। तस्मात् निचि कृते भोजी इति सम्पन्नः। लट्लकारे प्रथमपुरुषे एकवचने भोजयति इति सम्पन्नम्। भुजधातोः अर्थः प्रत्यवसान आहारार्थकः, खादनार्थकः, भोजनार्थकः। एतस्य निजरहिते प्रयोगः कथं स्यात् जानन्ति वा? भुङ्क्ते। कथं भवति? भुजधातोः निजरहिते प्रयोगः कथमस्ति? पुत्रः भोजनं भुङ्क्ते। भुङ्क्ते। भुङ्क्ते इति भवति। पुत्रं भुङ्क्ते। पुत्रं भुङ्क्ते न पुत्रः भुङ्क्ते। पुत्रं भुङ्क्ते इति वदति चेत् पुत्रमेव खादति इति अर्थः आयाति। कः भुङ्क्ते? पुत्रः। पुत्रः किं भुङ्क्ते? भोजनं भुङ्क्ते। भोजनं भुङ्क्ते अथवा ओदनं भुङ्क्ते। ओदनं भुङ्क्ते पुत्रः। अत्र भुजधातोः निजरहिते प्रयोगे कर्ता कः अस्ति? पुत्रः। पुत्रः कर्ता। तस्य अधुना कर्मसंज्ञा भवति। कदा कर्मसंज्ञा भवति पुत्रस्य? यदा अन्यः कश्चन एतं प्रेरयति तदा भुजधातोः नीचं कुर्वन्ति। भोजयति इति यदा निष्पन्नं तदा तत्र पुत्रस्य का संज्ञा भवति? कर्मसंज्ञा। कर्मसंज्ञा भवति। स्पष्टमिदम्? आं भगिनि। अधुना एतद् वाक्यं पश्यामः। पुत्रः ओदनं भुङ्क्ते। अनुत्पन्ने निचि कर्ता पुत्रः। उत्पन्ने निचि भुजधातोः यदा निचं कुर्मः तदा पुत्रस्य कर्मसंज्ञा अनेन सूत्रेण भवति। अनन्तरं शब्दकर्मकाणाम् उदाहरणं। शब्दकर्मकाणां विषये बहु वक्तव्यम् अस्ति इति पूर्वम् उक्तवती। केचन प्रश्नाः अपि केचन संशयाः अपि भवद्भिः पृष्टाः। इतोपि तस्य विवरणम् अग्रे आगमिष्यति इति उक्तं। तत् वयं पठिष्यामः क्रमेण। अत्र तु एकैकस्य उदाहरणं केवलं दत्तं। तावता शब्दकर्म इत्यस्य अर्थः कः दृष्टः? शब्दकर्म नाम शब्दः यत्र कर्मत्वेन अस्ति। शब्दः यस्यां क्रियायां कर्मत्वेन वर्तते सः शब्दकर्मकः इति कश्चन अर्थः अस्ति। अन्यः अपि अर्थः वर्तते। तम् अनन्तरं वयं विचारयामः। एतम् अर्थम् आदौ पश्यामः। शब्दः कर्मत्वेन स्यात्। तस्य यदि तादृशः धातुः प्रयुक्तः तत्र निजरहिते यः कर्ता तस्य निजन्ते कर्मसंज्ञा भवति। गुरुः शिष्यं श्लोकं पाठयति इति वाक्यं। गुरुः शिष्यं श्लोकं पाठयति। अत्र पाठयति इति पठधातोः निजन्ते लटि निष्पन्नं रूपं। निजरहिते किं स्यात्? पठति
शिष्यः श्लोकं पठति। शिष्यः श्लोकं पठति। श्लोक इति शब्दस्वरूपमेव, अतः अत्र पठ इति शब्दकर्मकः वर्तते धातुः इति कारणेन यदा तस्मान् निज् प्रत्ययः क्रियते तदा निजरहिते यः कर्ता शिष्यः तस्य अनेन सूत्रेण कर्मसंज्ञा। शिष्यः श्लोकं पठति इति निजरहिते वाक्यम्, अनुत्पन्ने निचि शिष्यः कर्ता, अनेन पठधातोः निचि निष्पन्ने सति निच् प्रत्यये कृते सति शिष्यस्य कर्तुः कर्मसंज्ञायां शिष्यं श्लोकं पाठयति इति निष्पन्नम्। अत्र शब्दकर्म इत्यस्य अर्थः दत्तः। शब्दः कर्म यस्य धातोः सः, श्लोकः वेदः इत्यादयः शब्दाः शब्दरूपाः अत्र कर्मत्वेन यदि भवन्ति ते अत्र शब्दकर्म इत्यनेन स्वीक्रियन्ते। श्लोकम् इति पठधातोः कर्म अस्ति, स च शब्दरूपः, अतः शब्दकर्मकः अयं पठधातुः। तस्य प्रयोगे निजरहिते यः कर्ता शिष्यः तस्य अनेन सूत्रेण कर्मसंज्ञा भवति इति सिद्धम्। अकर्मकाः नाम जानन्ति खलु, यत्र किं जानन्ति अकर्मक इत्यस्य लक्षणानि बहुविधानि अस्माभिः दृष्टानि, यत्किञ्चिदपि वक्तुं शक्नुवन्ति अकर्मक नाम किं किम् अधीतम् अस्माभिः। न विद्यते कर्म इति एकमधीतम्। इतोपि अविद्यमानः कर्म यस्य धातुः। एवम् एतदपि अधीतम्। तदेव सः उक्तवान्, न विद्यते कर्म अविद्यमानकर्म इति उभयोः समान अर्थकत्वं, विग्रहवाक्ये भेदः वर्तते। अकर्मक इत्यस्य एकं तु उक्तम् उभाभ्याम्, अन्यत् किं पठितम्? फलव्यापारयोः समानाधिकरणम् एवम्। अन्यत् एतद् आदौ अस्माभिः पठितं किं, फलव्यापारयोः समानम् अधिकरणं यदि अस्ति तर्हि सः धातुः अकर्मकः धातुः इति अस्माभिः पठितं खलु। यत्र फलमपि व्यापारः अपि एकस्मिन्नेव अस्ति तर्हि सः अकर्मकः भवति इति, एवं न वा? अस्मिन् सूत्रे अकर्मक इत्यनेन कस्य ग्रहणम् इति तु अनन्तरं वयं मूले एव ज्ञास्यामः। मूलस्य विवरणं यदा पठामः तदा वयं ज्ञास्यामः। तावत्पर्यन्तम् अकर्मक नाम एतमेव अर्थं जानन्तु। कः अर्थः? यत्र फलं व्यापारः एकस्मिन्नेव भवति, फलव्यापारयोः समानाधिकरणं, तदत्र अकर्मक इत्यनेन ग्रहणम् इति चिन्तयन्तु। तादृशम् उदाहरणं किं वर्तते? उपवेशयति इति उदाहरणमत्र प्रदर्शयति। उपवेशयति, उपविश इति धातुः, उप उपसर्गपूर्वकः विष इति धातुः। उप उपसर्गपूर्वकः विषधातुः, अस्य कः अर्थः? जानन्ति वा अर्थम्? उपपूर्वक विषधातोः अर्थः कः इति जानन्ति वा? To sit. भाषान्तरे भवद्भिः उक्तम्। अर्थः कः इति चेत् तत्र उपवेशनं नाम आस्ते इति, उपवेशनम् आस्ते, आसनम् आसीदति, नाम पाद सा एका भङ्गिमा भवति इति खलु। तत्र व्यापारः अपि फलमपि एतद् उभयं कुत्र भवति? उपवेशनक्रियायाः फलं किम् इति चेत् किं सर्वेषाम् अङ्गानां विश्रान्तिः इति स्यात्, एवं न्यूनीकरणम् इति स्यात्। एतेषां यदि फलत्वेन स्वीकारः तर्हि तत् फलं कुत्र अस्ति? कर्तरि तस्मिन्नेव अस्ति, सा क्रिया अपि तस्मिन्नेव अस्ति। अतः अयम् उपविश इति कीदृशः वर्तते? सकर्मको वा अकर्मकः? अकर्मकः। अकर्मकः खलु। अयञ्च अकर्मकः अस्ति, अतः तस्य अकर्मकस्य धातोः प्रयोगे निजरहिते यः कर्ता अस्ति
अत्र अकर्मकधातुप्रयोगे तु कर्म दृश्यते वा? अकर्मकधातुप्रयोगे कर्म दृश्यते वा? आम् अकर्मकप्रयोगे कर्म दृश्यते वा अत्र? न दृश्यते। न दृश्यते। अतः किम् उदाहरणं किं पठितम् अस्माभिः? किम् उदाहरणं पठितम्? मासं मास्ते न अहं किं पृच्छामि, अधुना किम् अकर्मकस्य उदाहरणं दृष्टम्? उपवेशयति उपवेशयति इति उदाहरणं खलु। अत्र सामान्यतया यदा निजरहितः प्रयोगः क्रियते तदा किं वा वाक्यं स्यात्? पिता उपविशति। पिता उपविशति वा? पुत्रः पुत्र सत्यं सत्यं तदेव अहं विपरीतं। कः उपविशति? पिता उपविशति। पिता उपविशति। अत्र कर्ता कः? पिता। कर्म किञ्चित् अस्ति वा? कर्म अस्ति वा अत्र किमपि? नास्ति। अतः अयम् अकर्मकः एव धातुः। तस्य निजन्त तत्र निजरहिते कर्ता वर्तते पिता। अनुत्पन्ने निचि कर्ता कः? पिता। तस्य यदि उपपूर्वकविषधातोः निचं कुर्मः तदा यः कर्ता आसीत् निजरहिते पिता इति तस्य पितुः अनेन सूत्रेण गतिबुद्धिप्रत्यवसानार्थ इति सूत्रेण कर्मसंज्ञा तेन पितरम् इति सम्पन्नम्। पितरम् उपवेशे तस्य कर्मसंज्ञा भवति। कर्मणि अनभिहिते कर्मणि द्वितीया विभक्तौ पितरम् उपवेशयति। पुत्रः पितरम् उपवेशयति इति निष्पन्नम्। स्पष्टम्? अवगतवन्तो वा सर्वेपि? आम्। अनन्तरम् एतस्मिन् सूत्रे विद्यमानानां पदानां सार्थक्यम्। एतत् पदं नास्ति चेत् कः दोषः? पदस्य सत्वे एतत् पदमस्ति किं वा प्रयोजनम् इति विचारः अधुना क्रियते। गति इत्यादि किम्? अधुना प्रश्नः अत्र अस्ति। गति इत्यादि किम् इति प्रश्नः। गति इत्यादि किम् इति प्रश्नस्य आशयः कः इति चेत् गतिबुद्धिप्रत्यवसानार्धशब्दकर्मा कर्मक इति एतेषां ग्रहणं किमर्थम्? सूत्रे अणौ कर्ता नौ कर्मसंज्ञकः इति एतावदेव भवतु। निजरहिते यः कर्ता सः कर्मसंज्ञकः स्यात्। यद्यपि एतस्य सूत्रस्य विधित्वं वा नियमत्वं वा इत्यपि विचारः अस्ति। तस्मिन् विचारे वयं ज्ञास्यामः अत्र किं माहात्म्यम् इति। यतोहि अत्र कर्मसंज्ञा कर्तुरीप्सिततमं कर्म इति सूत्रेणैव कर्मसंज्ञा सिद्धा। एतत् सूत्रमेव नापेक्षते इति आशङ्क्य समाधानत्वेन तत्र कानिचन वाक्यानि प्रदर्शयति। सिद्धान्तत्वेन कानिचन वाक्यानि वदति तत्र। तावता अत्र वयं सूत्रे विद्यमानानां पदानां सार्थक्यं खलु विचारयामः। अतः अस्मिन् सूत्रे गति बुद्धि प्रत्यवसानार्थ शब्दकर्म अकर्मक इति एतेषां ग्रहणं किमर्थम् इति चेत् एतेभ्यः भिन्नाः यदि धातवः भिन्नार्थकाः धातवः गत्यर्थकाः न सन्ति, बुद्ध्यर्थकाः न सन्ति, प्रत्यवसानार्थकाः न सन्ति। तेभ्यः भिन्नाः यदि धातवः वर्तन्ते तेषां निजन्तप्रयोगे तु एतेषां गतिबुद्धिप्रत्यवसानार्थशब्दकर्मा कर्मक इति ये सन्ति एतेभ्यः भिन्नाः यदि प्रयुक्ताः तत्र निजरहिते यः कर्ता तस्य निजन्तप्रयोगे कर्मसंज्ञा न स्यात्। स्पष्टम्? उदाहरणं प्रदर्शयति।
पाचयति ओदनं देवदत्तेन देवदत्तः ओदनं पचति निज् रहिते वाक्यं किं वर्तते पाचयति ओदनं देवदत्तेन इति निजन्तप्रयोगः पाचयति इति निज् रहिते किं वाक्यं स्यात् पचति पचति वा भगिनि पचति इति वाक्यं भवति पचति इत्यत्र कर्ता कः पचति इति पदं वाक्यं देवदत्तः एव देवदत्तः अतः वाक्यं किं वर्तते देवदत्तः पचति पदं किमस्ति पचति इति निजरहिते तिङन्तं पदं तत्प्रयुज्य वाक्यं किं भवति देवदत्तः पचति इति वाक्यं निष्पन्नं देवदत्तः पचति कश्चन अन्यः आयाति यज्ञदत्तः सः किं करोति देवदत्तं प्रेरयति क्षुधा अस्ति एतत् पक्त्वा भोजय इति तदा यज्ञदत्तः देवदत्तं प्रेरयति इति कृत्वा पच इत्यस्मात् प्रत्ययः कः क्रियते निच् प्रत्ययः क्रियते तदा पाचयति इति लटि निष्पन्नं रूपं निजन्तस्य लटि निष्पन्नं किं रूपं पाचयति इति रूपं निष्पन्नं तत्र पचति इत्यत्र यः कर्ता कः पचति इत्यत्र कर्ता देवदत्त कः अत्र कर्ता कः वर्तते पचति इत्यत्र कर्ता कः देवदत्तः देवदत्तः अधुना यज्ञदत्तः आगत्य प्रेरयति तदा यज्ञदत्तः देवदत्तं प्रेरयति इति कृत्वा पाचयति इति प्रयोगः निजन्तप्रयोगः निष्पन्नः पचति इत्यत्र निजरहिते यः कर्ता देवदत्तः तस्य कर्मसंज्ञा भवति वा पाचयति इति निजन्तप्रयोगे पाचयति इति निजन्तस्य प्रयोगे अत्र देवदत्तस्य कर्मसंज्ञा भवति वा इति प्रश्नः देवदत्तं तु कर्ता एव भवेत् पूर्वं कर्ता आसीत् यथा पुत्रः वनं गच्छति पिता पुत्रं वनं गमयति इति वाक्यं तत्र पुत्रः इति कर्ता अनन्तरं तस्य कर्मसंज्ञा कृता पुत्रं वनं गमयति इति निष्पन्नम् अत्र सूत्रेण कर्म संज्ञा भवति केन सूत्रेण अत्र देवदत्तस्य करणसंज्ञा भवति करणसंज्ञा भवति वा देवदत्तेन ओदनं पाचयति इति गतिबुद्धिप्रत्यवसानार्थशब्दका कर्मकर्मकाणाम् एतत् सूत्रेण कर्म भवति कस्य देवदत्तस्य वा न देवदत्तः एव आम् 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 अन्ये किं वदन्ति देवदत्तः ओदनं पचति यज्ञदत्तः देवदत्तं प्रेरयति देवदत्तस्य कर्मसंज्ञा प्राप्नोति वा अनेन सूत्रेण देवदत्तस्य कर्मसंज्ञा भवति वा न भवति अनेन सूत्रेण न भवति यतोहि पच धातोः ग्रहणं गत्यर्थके बुद्ध्यर्थके एतादृशु नास्ति एवम् एवम् एवं साधु अवगतं वा सूत्रं किं वदति गत्यर्थकाः धातवः बुद्ध्यर्थकाः धातवः प्रत्यवसानार्थकाः धातवः शब्दकर्मकाः अकर्मकाः यदि एते प्रयुक्ताः निजरहिते कर्ता निजन्ते कर्मसंज्ञकः इति खलु अस्माभिः सूत्रार्थः पठितः एवं न वा पच इति अयं धातुः पच धातोः अर्थः कः गतिः इति अर्थो वा पच धातोः अर्थः गतिः भवति वा गमनं नैव भवति बुद्ध्यर्थको वा भोजन उपायं खलु भोजन भोजनार्थकः नाम कः उक्तः पचति इत्यस्य भोजनं करोति इत्यर्थो वा भुङ्क्ते इति अर्थो वा पचनक्रिया न भवति चेत् भोजनं कथं भवति तद्भवतु तर्हि एतत् कथम् अस्ति काचित् युक्तिरस्ति पक्वक्रिया कः अर्थः प्रत्यवसानार्थ इत्यस्य अर्थः कः
भोजनार्थं यत्किञ्चिदस्ति तत्सर्वं तत्र प्रत्यवसानार्थकाः भवन्ति वा? धनस्य सम्पादनं यदि न करोति, यदि आयः नास्ति तर्हि कथं भोक्तुं शक्नोति इति कृत्वा अर्जनमपि धनार्जनमपि अत्र प्रत्यवसानार्थकत्वं भवति वा? न न महोदय न यदि अहं पाठयामि अतः धनं प्राप्नोमि अतः अहं भोक्तुं शक्नोमि अतः पाठनमपि प्रत्यवसानार्थकं भवति वा? न महोदय भवता यथा उक्तं तथा तु एते सर्वेपि प्रत्यवसानार्थकाः यतोहि सर्वोऽपि लोकः भोजनाय एव कार्यं करोति अन्याः क्रियाः सर्वाः अपि भोजनार्थम् एव प्रायः क्रियमाणाः सन्ति तर्हि एतावता भवता उक्तेन सिद्धान्तेन वा अन्येन केनापि पक्षेण वा कः अर्थसिद्धः सर्वाः क्रियाः प्रत्यवसानार्थकाः सिद्धाः एवं न वा स्पष्टम् असाधु अतः अत्र प्रत्यवसानार्थका इत्यनेन कस्य ग्रहणं केवलं भोजनार्थकाः तन्निमित्तं याः क्रियाः भवन्ति तासाम् अत्र ग्रहणं नास्ति स्पष्टम् आम् महोदय एवं च अत्र अतः पच इति गत्यर्थकः नास्ति एवं बुद्ध्यर्थकः अस्ति वा आम् पच इति बुद्ध्यर्थको वा न न बुद्ध्यर्थकः नास्ति प्रत्यवसानार्थको वा नास्ति शब्दकर्मकः वा अत्र शब्दः कर्मत्वेन अस्ति वा पचति इत्यत्र नास्ति अकर्मको वा पच धातुः अतः अत्र पच इति यः वर्तते सः गत्यर्थकः न बुद्ध्यर्थकः न प्रत्यवसानार्थकः न शब्दकर्मकः अपि नास्ति अकर्मकः अपि नास्ति अतः पाचयति इति निषन्तप्रयोगे पचति इत्यत्र यः कर्ता देवदत्तः तस्य कर्मसंज्ञा अनेन भवति वा नैव भवति खलु अतः देवदत्तेन पाचयति इत्येव भवति देवदत्तं पाचयति इति प्रयोगः सिद्ध्यति वा न सिद्ध्यति अन्ये इतोपि चिन्तयन्ति वा प्रायः ऋजन्त प्रयोगे ये गत्यर्थकाः बुद्ध्यर्थकाः प्रत्यवसानार्थकाः शब्दकर्मकाः अकर्मकाः एते ये धातवः एते अर्थकाः ये धातवः तेषां प्रयोगे यः अणौ कर्ता स ऋजन्त प्रयोगे कर्म भवति और एतेषां धातूनां पृथक् ये धातवः सन्ति तेषां प्रयोगे यः अणौ यः कर्ता स ऋजन्त प्रयोगे कर्ता भवति अप्रधानकर्ता भवति तदा कर्तृकरणयोस्तृतीयानेन तृतीया भवति तदा देवदत्तेन पाचयति यज्ञदत्ता देवदत्तेन पाचयति अन्येषां सर्वेषां धातूनां प्रयोगे स अणौ यः कर्ता स ऋजन्त प्रयोगे कर्ता भवति अप्रधानकर्तृत्वेन तत् तृतीया भवति देवदत्तेन अन्ये अवगतवन्तो वा न वा इति किम् अन्ये सर्वे अवगतवन्तो वा अवगतं भगिनि अतः अत्र देवदत्तः यः वर्तते सः कर्ता एव अस्ति अनेन कर्मसंज्ञा तु न भवति किमर्थं पच इति यः वर्तते सः गत्यर्थकः न प्रत्यवसानार्थकः न बुद्ध्यर्थकः न ये उक्ताः विषयाः सूत्रे तेषु पच इत्यस्य सम्बन्धः नास्ति तैः सह अतः तस्य प्रयोगे कर्मसंज्ञा देवदत्तस्य न भवति यदि अधुना विचारः कः यदि अस्मिन् सूत्रे गत्यादयः शब्दाः यदि न सन्ति गतिबुद्धिप्रत्यवसानार्थ इति सूत्रे गति बुद्धि प्रत्यवसानार्थ शब्दकर्म अकर्मक इति एते शब्दाः एव न सन्ति इति चिन्तयन्तु तर्हि पाचयति ओदनं देवदत्तेन एतद्वाक्यं साधु भवति वा आम् प्रश्नः अवगतो वा अहं पुनः पृच्छामि यदि
गतिबुद्धिप्रत्यवसानार्थ इति सूत्रे अहं लिखित्वा प्रदर्शयामि। किं सूत्रं? गतिबुद्धिप्रत्यवसानार्थ शब्दकर्माकर्मकाणाम् अणिकर्ता स नौ इति एतावदेव सूत्रमस्ति इति चिन्तयन्तु। अणिकर्ता सनौ एतावदेव सूत्रमस्ति। गतिबुद्धिप्रत्यवसानार्थ इति तत् पदमेव नास्ति इति चिन्तयन्तु। तदा किं भवति? सूत्रस्य अर्थः कः भवति? अणिकर्ता सनौ नाम अत्र पूर्वस्मात् सूत्रात् कर्म इति पदस्य अनुवृत्तिः। एतेन सूत्रार्थः कः निष्पन्नः? कः निष्पन्नः सूत्रार्थः? अणिकर्ता क्रियापदस्य कर्ता अनिच्रूपे यः कर्ता सः निच्रूपे कर्मसंज्ञा भवति इति खलु सिद्धः। किमपि या कापि क्रिया भवतु, यः कोऽपि धातुः भवतु, एतावदेव सूत्रं यदि स्यात् तर्हि निजरहिते यः कर्ता अस्ति सः निजन्तप्रयोगे कर्मसंज्ञकः इति सूत्रार्थः निष्पन्नः। एवं सति देवदत्तः पचति इति वाक्यम्। अत्र निच् प्रयोगः अस्ति वा? न। देवदत्तः ओदनं पचति इति चिन्तयन्तु। देवदत्तः ओदनं पचति। अत्र निच् अस्ति वा? पच इत्यस्मात् नास्ति। अतः एषः अनिच्, निजरहितः। अत्र कर्ता कः? देवदत्तः कर्ता। अस्य किं भवेत्? पाचयति इति निजन्तप्रयोगे पचति इति यद्वर्तते तस्य पाचयति इति निजन्तप्रयोगे अस्य देवदत्तस्य कर्तुः का संज्ञा स्यात्? कर्मसंज्ञा। तर्हि किं वा वाक्यं भवेत्? देवदत्तम् ओदनं पचति। पचति न, पाचयति। देवदत्तम् ओदनं पाचयति इति खलु भवेत्। एषः असाधुः वर्तते। केवलम् अवगमनाय एवं वदामि। असाधुः अयं केवलं प्रत्युदाहरणत्वेन अत्र प्रदर्श्यते। देवदत्तमोदनं पाचयति इति अनिष्टप्रयोगः। तादृशाः प्रयोगाः एव न सन्ति संस्कृते वाङ्मये। देवदत्तमोदनं पाचयति इति इष्टं किं? देवदत्तेन ओदनं पाचयति इति। यदा सूत्रम् एवं स्यात्, अणिकर्ता सनौ इति एतावदेव सूत्रं स्यात्, देवदत्तेन ओदनं पाचयति इति वाक्यः असाधुः भवति। देवदत्तम् ओदनं पाचयति इति वाक्यं साधु भवति। परन्तु एतत् महदनिष्टम्। स्पष्टमिदम्? अणिकर्ता सणो इत्येतावदेव सूत्रं भवति चेत् यः कोऽपि धातुः तस्मात् निच् न कृतः तस्याम् अवस्थायां यः कर्ता तस्य कर्तुः धातोः निजन्तप्रयोगे कर्मसंज्ञा भवति इत्यर्थः सिद्ध्यते। तेन एकेऽपि वा धातवः भवन्तु तेषां निजन्तप्रयोगे निजरहिते ये कर्तारः सन्ति ते कर्मसंज्ञकाः भवन्ति। तच्च अनिष्टम्। यतो हि वाङ्मये तथा सर्वेषां धातूनां निजन्तप्रयोगे पूर्वं निजरहिते कर्तॄणां निजन्ते कर्मसंज्ञा रूपत्वेन प्रयोगः न दृश्यते। अतः किं वदति सूत्रे? केवलं केचन एव धातवः सन्ति येषां प्रयोगे कर्ता कर्मसंज्ञकः भवति, प्रयोज्यकर्ता कर्मसंज्ञकः भवति इति। तादृशाः केचन एव धातवः केते इति वदति गतिबुद्धिप्रत्यवसानार्थशब्दकर्माकर्मक इति। तत्पदमेव न स्यात् तर्हि सर्वेषां धातूनां निजन्तप्रयोगे प्रयोज्यकर्तुः कर्मसंज्ञा प्राप्नुयात्। तदा च देवदत्तेन पाचयति इति प्रयोगः असाधुः स्यात्, देवदत्तं पाचयति इति प्रयोगः साधुः स्यात् इति एषः दोषः। अवगतमिदम्? अतः किं वदति सूत्रं किं भवेदिति वदति सूत्रे? गतिबुद्धि इत्यादि पदम् अपेक्षते। तस्य पदस्य अभावे अयम् अर्थः एव
न सिद्ध्यति इति तस्य पदस्य सार्थकतां बोधयति। पाचयति ओदनं देवदत्तेन इति। अनन्तरम् अन्यन्तानां किं गमयति देवदत्तः यज्ञदत्तं तम् अपरः प्रयुङ्क्ते गमयति देवदत्तेन यज्ञदत्तं विष्णुमित्रः। एतस्यापि विवरणं पठामः। अन्यन्तानां किम् इति सूत्रं किं वर्तते? गतिबुद्धि प्रत्यवसानार्थ शब्दकर्मा कर्मकाणाम् अणिकर्ता सनौ इति खलु अस्ति। अणिकर्ता, अणिकर्ता नाम कः अर्थः पठितः? निजन्तरहित धातोः कर्ता। कः अर्थः पठितः? नाम निजन्तः यः नास्ति तादृशे धातु प्रयोगे यः कर्ता अस्ति सः अणिकर्ता इति अस्माभिः अर्थः दृष्टः। अनुत्पन्ने निचि यः कर्ता इति खलु दृष्टः। यदि एवं न स्यात् नाम गतिबुद्धि प्रत्यवसानार्थ शब्दकर्मणां सणौ इत्येव सूत्रं स्यात्। गतिबुद्धि प्रत्यवसानार्थ शब्दकर्मकाणाम् अणिकर्ता सः इति नास्ति, नौ इत्येव अस्ति। तावता किं भवति? तेन सूत्रार्थः कः भवति? निजरहिते यः कर्ता इति अर्थः न सिद्ध्यति, एवं न वा? अणौ सः इति उक्तत्वात् अणिकर्ता सः इति उक्तत्वात् निजरहिते यः कर्ता सः कर्मसंज्ञकः इति। निजरहिते यः कर्ता अस्ति, गच्छति इति निजरहिते यः कर्ता रामः इति कर्ता, तस्य निजन्ते प्रयोगे कर्मसंज्ञा इति खलु उक्तम्। यदि अणि इति पदम् अणिकर्ता इति पदमेव न स्यात् तर्हि किं भवेत्? निजन्तप्रयोगे अपि यः कर्ता तस्यापि पुनः निजन्तप्रयोगे कर्मसंज्ञा स्यात्। एतद् वदामि। यदा देवदत्तः क्वचित् ध्वनिः अस्ति, शुनकानां ध्वनिः एवं पत्राणां ध्वनिः क्वचित् अस्ति। देवदत्तः ग्रामं गच्छति इति वाक्यम्। अधुना देवदत्तं कश्चन अन्यः प्रेरयति। कः? यज्ञदत्तः इति चिन्तयन्तु। यज्ञदत्तः किं करोति? प्रेरयति। तदा किं भवति वाक्यम् इति चेत् यज्ञदत्तः किं भवति वाक्यं? यज्ञदत्तः देवदत्तं ग्रामं गमयति। यज्ञदत्तः देवदत्तं ग्रामं गमयति। अधुना अन्यः कश्चन आगतः यज्ञदत्तं प्रेरयति। एतं यज्ञदत्तं प्रेरयति कः? विष्णुमित्रः इति चिन्तयन्तु। एषः प्रयोजकः अस्ति, एतं पुनः अन्यः प्रेरयति। तदापि किं भवति? निजन्तात् पुनः निज् भवति। गमीति निजन्तः पुनः तस्मात् निज् भवति, तथापि रूपं गमयति इत्येव भवति। निजन्तान् निज् कृते अपि भेदः नास्ति प्रयोगे। निजन्ते यः प्रयोगः निजन्तान् निज् कृते अपि स एव प्रयोगः। अवगतं वा? एवं निजन्तान् निचि कृते सति गमयति इत्यस्य निजन्तस्य पुनः निच् प्रत्यये गमयति इत्येव निष्पन्नं। परन्तु अत्र निच् द्वयं वर्तते। एकः प्रेरकः यज्ञदत्तः देवदत्तं प्रेरयति। यज्ञदत्तं कः प्रेरयति? विष्णुमित्रः प्रेरयति। अतः विष्णुमित्रः एकः प्रेरकः। सः कं प्रेरयति? यज्ञदत्तं। यज्ञदत्तः कं प्रेरयति? देवदत्तम् इति
अत्र गमयति इति निजन्तः अस्ति तस्य निजन्तस्य प्रयोगे कर्ता कः निजन्तस्य प्रयोगे कर्ता कः देवदत्तः विष्णुदत्तः न अहं केवलम् एतद् इतोपि नास्ति इदं केवलम् एतावदेव वाक्यम् इति चिन्तयन्तु अत्र कर्ता कः गमयति इत्यत्र कर्ता कः विष्णुप्रियः ग्रामं गमयति कर्ता कः यज्ञदत्तः कर्ता यज्ञदत्तं पुनः अन्यः कश्चन प्रेरयति तर्हि विष्णुमित्रः कर्ता इति तद्भवतु अत्र यज्ञदत्तः कर्ता अस्ति कस्यां क्रियायां देवदत्तस्य प्रेरणक्रियायां निजन्तप्रयोगे कुत्र कर्ता अस्ति यज्ञदत्तः गमयति गमि इति निजन्तप्रयोगे कर्ता अस्ति कः यज्ञदत्तः निजन्ते गमयति इति निजन्ते कर्ता यज्ञदत्तः यदा पुनः गमयति इति निजन्तात् नाम गमि इति निजन्तात् पुनः नीचं यदा कुर्मः निजन्तान् नीच् प्रत्ययं यदा उत्पादयामः तदा निजन्ते यः कर्ता यज्ञदत्तः तस्य यज्ञदत्तस्य पुनः कर्मसंज्ञा स्यात् कदा अयं क्लेशः सूत्रे अनिकर्ता इति पदाभावे कः क्लेशः निजरहिते कर्ता इति अर्थः सिद्धः अनिकर्ता इति शब्देन अनिकर्ता इति प्रयोगेन निजरहिते यः कर्ता इति अर्थः निष्पन्नः यदि एतत् पदमेव न स्यात् तर्हि किं भवति निजरहिते कर्ता वा भवतु निजसहिते कर्ता वा भवतु तस्य कर्तुः पुनः निजन्तप्रयोगे कर्मसंज्ञा भवति इत्यर्थः सिद्ध्यति एतेन किं निजरहिते कर्तुः कर्मसंज्ञा सिद्ध्यति तत्र नास्ति दोषः निजन्तप्रयोगे यः कर्ता तस्यापि कर्मसंज्ञा प्राप्नोति सः अस्ति दोषः पूर्वम् अनिकर्ता इति उक्तत्वात् केवलः यः कर्ता निजरहिते तस्य कर्मसंज्ञा कृता यदा निजन्तः प्रयुक्तः गमयति इति तत्र प्रयोजकः कर्ता अस्ति यज्ञदत्तः देवदत्तं ग्रामं गमयति यज्ञदत्तः अधुना अस्य यज्ञदत्तस्यापि गमयति इति निजन्तः यः प्रयुक्तः तस्य गमि इति निजन्तान् निष्प्रत्यये कृते गमयति इति पुनः निज द्वयसहितं यन्निष्पन्नं तस्य प्रयोगे अस्य प्रयोजककर्तुः यज्ञदत्तस्य कर्मसंज्ञा स्यात् कुत्रचित् ध्वनिरस्ति कुत्र अवगतो वा यज्ञदत्तः देवदत्तं ग्रामं गमयति इति वाक्ये दोषः कः आयाति अणिकर्ता इति पदाभावे दोषः कः गमि इति निजन्तान् निच् कृते सति गमयति इति पुनः निच् द्वयसहितं रूपं निष्पन्नं तस्य प्रयोगे यः निजन्ते कर्ता अस्ति यज्ञदत्तः तस्य कर्तुः कर्मसंज्ञा स्यात् का संज्ञा स्यात् कर्मसंज्ञा कदा अयं दोषः भवति यदि अणिकर्ता इति पदं न स्यात् सूत्रे तर्हि अणिकर्ता इति प्रयुक्ते सति निच् रहिते यः कर्ता देवदत्तः तस्यैव कर्मसंज्ञा भवति निजन्तप्रयोगे न तु निजन्तप्रयोगे यः कर्ता यज्ञदत्तः तस्य कर्मसंज्ञा भवति पुनः निजन्तान्निच् प्रयोगे इति तेन यदि विष्णुमित्रः यज्ञदत्तं प्रेरयति देवदत्तं ग्रामं गमयितुं तथापि यज्ञदत्तस्य कर्मसंज्ञा न भवति इति अयं वर्तते उपयोगः अनिकर्ता इति पदस्य प्रयोगेन स्पष्टम् एवं वयं सामान्यतया कार्यालयेषु अन्येषु सर्वत्रापि वयं पश्यामः लोके कश्चन अधिकारी भवति सः अधिकारी तस्य अधः यथा मैनेजर टीम लीडर अनन्तरं तत्र तस्मिन् समुदाये विद्यमानः कश्चन उद्योगी तदुपरि गणनायकः तदुपरि कश्चन इतोपि निर्देशकः इति चिन्तयन्तु अयं निर्देशकः
एतं गणनायकं प्रेरयति एतत् कार्यं कारयतु इति अयं गणनायकः गणे विद्यमानान् सर्वान् पुनः प्रेरयते अयम् आदौ प्रेरकः तदनन्तरम् एषः तदनन्तरम् अपरः इति यदि एवं अस्ति व्यवस्था तत्र निजन्तान् निज् प्रत्यये कृते कर्तुः कर्मसंज्ञावारणार्थम् अनिकर्ता इति पदम् उपयुक्तं भवति इति एतावता तत्र अनयोः पदयोः सन्निवेशनेन कः उपयोगः इति निरूपितः स्पष्टम् एतावत् सर्वैः अवगतं वा आम् सर्वे अवगतवन्तो वा कुत्रापि संशयः अथवा भ्रान्तिः अस्ति वा अधुना प्रश्नाः सन्ति चेत् प्रष्टुं शक्नुवन्ति इतोपि 10 निमेषाः सन्ति खलु प्रश्नाः सन्ति चेत् एतावता पाठिते अंशे क्वचित् प्रश्नाः यदि स्युः तर्हि पृच्छन्तु महोदय किञ्चित् कार्यमस्ति अहं विरमामि क्षम्यताम् अस्तु अन्ये केऽपि प्रश्नाः सन्ति चेत् प्रष्टुं शक्नुवन्ति महोदय णिच् यदा द्विवारं णिच् भवति तदा एकस्य लोपः नेरनिनि इति अनिडादो आर्धधातुके परे नेः लोपः अस्तु अस्तु महोदय इतोपि एकः प्रश्नः विष्णुमित्रः यदा अन्यः प्रयोजकः भवति तो विष्णुमित्रः यज्ञदत्तेन देवदत्तं ग्रामं गमयति एवं एवं यदा महोदय यदा पाचयति या लेखयति इत्यादीनां धातूनां प्रयोगे यदि प्रयोजकः अन्यः एव यदि एवमेव इदमेव अयमेव वाक्यं यदा विष्णुमित्रः यज्ञदत्तेन देवदत्तेन ओदनं पाचयति एवं भवति यदा एवं भवति न भवेत् तथैव भवेत् तथैव भवेत् यतोहि अनविहितकर्तारः सन्ति तत्र आम् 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 महोदय आदिशति गुरुः शिष्यम् आदिशति अस्य निजन्ते आदेशयति एवं आदेशयति महोदय एतत् पाठम् अहं पुनरेकवारं पठित्वा अग्रिमे कक्षायां प्रश्नानि पृच्छामि विलम्बेन अहं गृहस्य बहिः आसम् अत्र अतीव वृष्टिः भवति ओहो अन्येषां कस्मिन् भागे वृष्टिः भवति अन्येषां प्रश्नाः सन्ति वा व्याकरणेन अनेन पाठेन सम्बद्धाः प्रश्नाः अत्र प्रष्टव्याः नास्ति